श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगेश शाश्वत शरण्य भवाब्धिपोत लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्रमरुदर्क किरीटकोटि संघट्टिताङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुचसरोरुहराजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरादितस्य आर्तस्य मत्सर निदाघनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमतिघोरमगाधमूलम् संप्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देवकृपणा पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रह ग्रसन निग्रह विग्रहस्य व्यग्रस्य रागरसनोर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघबीजमनन्त कर्म शाखाशतं करणपत्रमनङ्गपुष्पम् आरुह्य दुःखफलितं पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्पघनवक्त्र भयोग्रतीव्र दंष्ट्राकराल विषदग्ध विनष्टमूर्ते नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार दावदहनातुरभीकरोरु ज्वालावलीभिरतिदग्धतनूरहस्य त्वत्पादपद्मसरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार जालपतितस्य जगन्निवास सर्वेन्द्रियार्थबडिशाग्रझशोपमस्य प्रोत्कण्डित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। परालम्बम्। संसारभीकरकरीन्द्रकराभिघाता निष्पिष्टवर्मवपुषः सकलार्तिनाश। प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मीं नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृतविवेकमहाधनस्य चोरैः प्रभो बलिभिरिन्द्रियनामधेयैः मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मीं नृसिंह मम देहि करावलम्बम्। लक्ष्मीपदे कमलनाभसुरेश विष्णो वैकुण्ठकृष्ण मधुसूदन विश्वरूप ब्रह्मण्यकेशव जनार्दन चक्रपाणे देवेश देहि कृपणस्य करावलम्बम्। लक्ष्मीं नृसिंह चरणाब्जमधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शङ्करेण। एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। नृसिंहकवचं भक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकम्। ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभम् लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितम् चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितम् श्रिया सुशोभितोरस्कं रत्नकेयूरमुद्रितम् तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिष्ठस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितम् स्वकृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तम्भवासः पालं मे रक्षतु ध्वनिम्। नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु हरिः मुनिवर्यास्तुतिप्रियः। नासा मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम। वक्त्रं पात्विन्दुवदनः सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत्। दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः। हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः। नाभिं मे पातु नृहरिः स्वनाभि ब्रह्म संस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिम्। गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् ऊरू मनोभवः पातु जानुनी नररूपधृक्। जङ्घे पातु धराभारा हर्ता योऽसौ नृकेसरी सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः। सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुम्। महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः। महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैरृतौ। पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः। नृसिंहः पातु वायव्यां सौम्यां भीषणविग्रहः। ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः। संसारभयतः पातु मृत्योर्मृत्युर्नृकेशरी। इदं नृसिंहकवचं प्रह्लादमुखमण्डितम्। भक्तिमान् यः पठेन्नित्यं सर्वपापैः प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घायुरुपजायते। यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम्। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणम्। वृश्चिकोरगसम्भूत विशापहरणं परम्। ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणम्। भूर्जे वा तालपत्रे वा कवचं लिखितं शुभम्। करमूले धृतं येन सिद्ध्येयुः कर्मसिद्धयः। देवासुरमनुष्येषु स्वं स्वं एव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः। सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति। 32 सहस्राणि पठेत् शुद्धात्मविद्नृभिः। कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम्। तिलकं बिभ्र्याद्यस्तु तस्य ग्रहभयं हरेत्। त्रिवारं जपमानस्तु दत्तं वार्याभिमन्त्र्य च। प्राशयेद्यं नरं मन्त्रं नृसिंहध्यानमाचरेत्। तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः। किमत्र बहुनोक्तेन नृसिंहः सदृशो भवेत्। मनसा चिन्तितं यत्तु सतच्चाप्नोत्यसंशयम्। गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हरन्तं दीप्यन्तं तापयन्तं दिवि भुवि संक्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं करनिकरशतैर्दिव्यसिंहं नमामि। इति श्रीब्रह्माण्डपुराणे प्रह्लादोक्तं श्रीनरसिंहकवचं सम्पूर्णम्।